नवदुर्गास्तुती प्रथमा शैलपुत्री च द्वितीया ब्रह्मचारिणी तृतीया चन्द्रघण्टेति कूष्माण्डेति चतुर्दिकी पञ्चमास्कन्दमातेति षष्टा काच्यायनेति च सप्तमा कालरात्री च अष्टमा चातिभैरवी नवमा सर्वसिद्धिश्चेती नवदुर्गाः प्रकीर्तितः अष्टादशपीठदेवतास्तुती लङ्कायां शङ्करी प्रोक्ता कामाक्षी काञ्चिकापुरे प्रद्युम्ने देवी चामुण्डा क्रोञ्चनामणि अलम्पुरे जोगुलाम्बा श्रीशैले भ्रमराम्बिका कोल्हापुरे महालक्ष्मीः ज्वाले ज्वालामुखी स्मृता पिठापुरे महाक्षेत्रे प्रसिद्धा पुरुहतिका गोदावर्यास्तटे पुण्ये वासरे च सरस्वती कन्याकुमार्यां कौमारी प्रयागे माधवी सुभा ओढ्याने गिरिजादेवी भुक्तिमुक्तिप्रदायिनी कास्याम् देवी विशालाक्षी माणिक्ये चित्रकोटिका कात्यायने कात्यायन्यश्चिते कामरूपिणी जम्बुकेशेखिलाण्डेसी सिक्तयोष्टादसेरिताः यान्नामस्मृतिमात्रेण मुक्तिः स्यात् करपिल्भवत्